शिवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखघ्नाय नमस्ते मखघातिने कुमारगुरुवे नित्यम् नीलग्रीवाय वेधसे पिनाकिने हविष्याय सत्याय विभवे सदा विरोहिताय धूम्राय व्याधिनेन पराजिते नित्यम् नीलशिखण्डाय शूलिने दिव्यचक्षुषे अन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सलिले ब्रह्मण्याय जिताय च विश्वात्मने। ओम।